श्रीमहाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय। शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय। निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय। परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच। कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय धीविचित्राय शम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे ते महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरोत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। श्रीमहाकालस्तोत्रं श्रीमहाकालार्पणमस्तु। ॐ श्रीमहाकालाय नमः।